श्री विष्णु पंजर स्तोत्रम ध्यानम परम परस्मात् प्रकृतेरनादिमेकम् निविष्टं बहुधा गुहायां सर्वालयं सर्वचराचरस्थं नमामि विष्णुं जगदेकनाथं। ओम विष्णु पंजरकं दिव्यं सर्वदुष्टनिवारणं उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनं त्रिपुरं दहमानस्य हरस्य ब्रह्मणो हितं तदहं संप्रवक्ष्यामि आत्मरक्षाकरं नृणां। पादौ रक्षतु गोविंदो जंघे चैव त्रिविक्रमः ऊरु मे केशवः पातु कटिं चैव जनार्दनः नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः वामपार्श्वं तथा विष्णुर् दक्षिणं मधुसूदनः बाहू वै वासुदेवश्च हृदि दामोदरस्तथा कंठं रक्षतु वाराहः कृष्णश्च मुखमण्डलम् माधवः करणमूले तु ऋषिकेशश्च नासिके नेत्रे नारायणो रक्षे ललाटं गरुडध्वजः कपोलौ केशवो रक्षेत् द्वैकुण्ठः सर्वतो दिशं श्रीवत्साङ्कश्च सर्वेषा मङ्गानां रक्षको भवेत्। पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहश्च नैऋत्यां माधवोऽवतु पुरुषोत्तमो वारुण्यां वायव्यां च जनार्दनः गदाधरस्तु कौबेर्या मीशान्यां पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनम् सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः विष्णुपञ्जरविष्टोऽहं विचरामि महीतले राजद्वारे पथे घोरे संग्रामे शत्रुसंकटे नदीषु च रणे चैव चोरव्याघ्रभयेषु च डाकिनी प्रेतभूतेषु भयं तस्य न जायते। रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर रक्षन्तु देवताः सर्वा ब्रह्मविष्णुमहेश्वराः। जले रक्षतु वाराहः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः। दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमाः पन्थानं दुर्गमं रक्षेत् सर्वमेव जनार्दनः। रोगविघ्नहतश्चैव ब्रह्मा गुरुतल्पगः स्त्रीहन्ता बालघाती च सुरापो वृषलीपतिः। मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः अपुत्रो लभते पुत्रं धनार्थी लभते धनं विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम् आपदो हरते नित्यं विष्णुस्तोत्रार्थसंपदा। यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमं मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति। गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः। सर्वकामं लभेदस्य पठनान्नात्र संशयः। जले विष्णुस्थले विष्णुः पर्वतमस्तके ज्वालामालाकुले विष्णुः
सर्वं विष्णुमयं जगत्। ओम विष्णुपंजरकं दिव्यं सर्वदुष्टनिवारणं उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनं त्रिपुरं दहमानस्य हरस्य ब्रह्मणोहितं तदहं संप्रवक्ष्यामि आत्मरक्षाकरं नृणां। पादौ रक्षतु गोविंदो जंघे चैव त्रिविक्रमः ऊरु मे केशवः पातु कटिं चैव जनार्दनः नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः वामपार्श्वं तथा विष्णुर् दक्षिणं मधुसूदनः बाहू वै वासुदेवश्च हृदि दामोदरस्तथा कंठं रक्षतु वाराहः कृष्णश्च मुखमण्डलं माधवः कर्णमूले तु ऋषिकेशश्च नासिके नेत्रे नारायणो रक्षे ललाटं गरुडध्वजः कपोलौ केशवो रक्षेत् द्वैकुण्ठः सर्वतो दिशं श्रीवत्साङ्कश्च सर्वेषा मङ्गानां रक्षको भवेत्। पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहश्च नैऋत्यां माधवोऽवतु पुरुषोत्तमो वारुण्यां वायव्यां च जनार्दनः गदाधरस्तु कौबेर्या मीशान्यां पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनं सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः विष्णुपञ्जरविष्टोऽहं विचरामि महीतले राजद्वारे पथे घोरे संग्रामे शत्रुसंकटे नदीषु च रणे चैव चोरव्याघ्रभयेषु च डाकिनी प्रेतभूतेषु भयं तस्य न जायते। रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर रक्षन्तु देवताः सर्वा ब्रह्म विष्णु महेश्वराः। जले रक्षतु वाराहः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः। दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमाः। पन्थानं दुर्गमं रक्षेत् सर्वमेव जनार्दनः रोगविघ्नहतश्चैव ब्रह्महा गुरुतल्पगः। स्त्रीहन्ता बालघाती च सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः। अपुत्रो लभते पुत्रं धनार्थी लभते धनं विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम् आपदो हरते नित्यं विष्णुस्तोत्रार्थसंपदा। यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमं मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति। गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः। सर्वकामं लभेदस्य पठनान्नात्र संशयः। जले विष्णुस्थले विष्णुर् विष्णुः पर्वतमस्तके ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत्। ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणं उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनं
त्रिपुरं दहमानस्य हरस्य ब्रह्मणो हितं तदहं संप्रवक्ष्यामि आत्मरक्षाकरं नृणां पादौ रक्षतु गोविन्दो जंघे चैव त्रिविक्रमः ऊरु मे केशवः पातु कटिं चैव जनार्दनः नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः वामपार्श्वं तथा विष्णुर् दक्षिणं मधुसूदनः बाहू वै वासुदेवश्च हृदि दामोदरस्तथा कंठं रक्षतु वाराहः कृष्णश्च मुखमण्डलम् माधवः करणमूले तु ऋषिकेशश्च नासिके नेत्रे नारायणो रक्षे ललाटं गरुडध्वजः कपोलौ केशवो रक्षेत् द्वैकुण्ठः सर्वतो दिशं श्रीवत्साङ्कश्च सर्वेषा मङ्गानां रक्षको भवेत् पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहश्च नैऋत्यां माधवोऽवतु पुरुषोत्तमो वारुण्यां वायव्यां च जनार्दनः गदाधरस्तु कौबेर्या मीशान्यां पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनम् सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः विष्णुपञ्जरविष्टोऽहं विचरामि महीतले राजद्वारे पथे घोरे सङ्ग्रामे शत्रुसङ्कटे नदीषु च रणे चैव चोरव्याघ्रभयेषु च डाकिनी प्रेतभूतेषु भयं तस्य न जायते रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर रक्षन्तु देवताः सर्वा ब्रह्मविष्णुमहेश्वराः जले रक्षतु वाराहः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमाः पन्थानं दुर्गमं रक्षेत् सर्वमेव जनार्दनः रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पगः स्त्रीहन्ता बालघाती च सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः अपुत्रो लभते पुत्रं धनार्थी लभते धनं विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम् आपदो हरते नित्यं विष्णुस्तोत्रार्थसंपदा यस्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमं मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः सर्वकामं लभेदस्य पठनान्नात्र संशयः जले विष्णुस्थले विष्णुः पर्वतमस्तके ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत् ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनम् त्रिपुरं दहमानस्य हरस्य ब्रह्मणो हितं तदहं संप्रवक्ष्यामि आत्मरक्षाकरं नृणां पादौ रक्षतु गोविन्दो
जंघे चैव त्रिविक्रमः, ऊरु मे केशवः पातु, कटिं चैव जनार्दनः, नाभिं चैवाच्युतः पातु, गुह्यं चैव तु वामनः, उदरं पद्मनाभश्च, पृष्ठं चैव तु माधवः, वामपार्श्वं तथा विष्णुर् दक्षिणं मधुसूदनः, बाहू वै वासुदेवश्च, हृदि दामोदरस्तथा, कंठं रक्षतु वाराहः, कृष्णश्च मुखमण्डलम्, माधवः कर्णमूले तु, ऋषिकेशश्च नासिके, नेत्रे नारायणो रक्षे, ललाटं गरुडध्वजः, कपोलौ केशवो रक्षेत्, द्वैकुण्ठः सर्वतो दिशं, श्रीवत्साङ्कश्च सर्वेषा, मङ्गानां रक्षको भवेत्। पूर्वस्यां पुण्डरीकाक्ष, आग्नेयां श्रीधरस्तथा, दक्षिणे नारसिंहश्च, नैऋत्यां माधवोऽवतु, पुरुषोत्तमो वारुण्यां, वायव्यां च जनार्दनः, गदाधरस्तु कौबेर्या, मीशान्यां पातु केशवः, आकाशे च गदा पातु, पाताले च सुदर्शनम्, सन्नद्धः सर्वगात्रेषु, प्रविष्टो विष्णुपञ्जरः, विष्णुपञ्जरविष्टोऽहं, विचरामि महीतले, राजद्वारे पथे घोरे, संग्रामे शत्रुसंकटे, नदीषु च रणे चैव, चोरव्याघ्रभयेषु च, डाकिनीप्रेतभूतेषु, भयं तस्य न जायते, रक्ष रक्ष महादेव, रक्ष रक्ष जनेश्वर, रक्षन्तु देवताः सर्वा, ब्रह्म विष्णु महेश्वराः, जले रक्षतु वाराहः, स्थले रक्षतु वामनः, अटव्यां नारसिंहश्च, सर्वतः पातु केशवः, दिवा रक्षतु मां सूर्यो, रात्रौ रक्षतु चन्द्रमाः, पन्थानं दुर्गमं रक्षेत्, सर्वमेव जनार्दनः, रोगविघ्नहतश्चैव, ब्रह्मः गुरुतल्पगः, स्त्रीहन्ता बालघाती च, सुरापो वृषलीपतिः, मुच्यते सर्वपापेभ्यो, यः पठेन्नात्र संशयः, अपुत्रो लभते पुत्रं, धनार्थी लभते धनं, विद्यार्थी लभते विद्यां, मोक्षार्थी लभते गतिम्, आपदो हरते नित्यं, विष्णुस्तोत्रार्थसंपदा, यस्त्विदं पठते स्तोत्रं, विष्णुपञ्जरमुत्तमं, मुच्यते सर्वपापेभ्यो, विष्णुलोकं स गच्छति, गोसहस्रफलं तस्य, वाजपेयशतस्य च, अश्वमेधसहस्रस्य, फलं प्राप्नोति मानवः, सर्वकामं लभेदस्य, पठनान्नात्र संशयः, जले विष्णुस्थले विष्णुर्, विष्णुः पर्वतमस्तके, ज्वालामालाकुले विष्णुः, सर्वं विष्णुमयं जगत्। ॐ विष्णुपञ्जरकं दिव्यं, सर्वदुष्टनिवारणम्, उग्रतेजो महावीर्यं, सर्वशत्रुनिकृन्तनम्, त्रिपुरं दहमानस्य, हरस्य ब्रह्मणो हितम्, तदहं संप्रवक्ष्यामि, आत्मरक्षाकरं नृणां, पादौ रक्षतु गोविन्दो, जंघे चैव त्रिविक्रमः, ऊरु मे केशवः पातु, कटिं चैव जनार्दनः, नाभिं चैवाच्युतः पातु, गुह्यं चैव तु वामनः,
उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः वामपार्श्वं तथा विष्णुर् दक्षिणं मधुसूदनः बाहू वै वासुदेवश्च हृदि दामोदरस्तथा कंठं रक्षतु वाराहः कृष्णश्च मुखमण्डलम् माधवः करणमूले तु ऋषिकेशश्च नासिके नेत्रे नारायणो रक्षे ललाटं गरुडध्वजः कपोलौ केशवो रक्षेत् द्वैकुण्ठः सर्वतो दिशं श्रीवत्साङ्कश्च सर्वेषा मङ्गानां रक्षको भवेत् पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहश्च नैऋत्यां माधवोऽवतु पुरुषोत्तमो वारुण्यां वायव्यां च जनार्दनः गदाधरस्तु कौबेर्या मीषान्यां पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनम् सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः विष्णुपञ्जरविष्टोऽहं विचरामि महीतले राजद्वारे पथे घोरे सङ्ग्रामे शत्रुसङ्कटे नदीषु च रणे चैव चोरव्याघ्रभयेषु च डाकिनीप्रेतभूतेषु भयं तस्य न जायते रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर रक्षन्तु देवताः सर्वा ब्रह्म विष्णु महेश्वराः जले रक्षतु वाराहः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमाः पन्थानं दुर्गमं रक्षेत् सर्वमेव जनार्दनः रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पगः स्त्रीहन्ता बालघाती च सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः अपुत्रो लभते पुत्रं धनार्थी लभते धनं विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम् आपदो हरते नित्यं विष्णुस्तोत्रार्थसंपदा यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमं मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः सर्वकामं लभेदस्य पठनान्नात्र संशयः जले विष्णुस्थले विष्णुः पर्वतमस्तके ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत् ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनं त्रिपुरं दहमानस्य हरस्य ब्रह्मणो हितं तदहं संप्रवक्ष्यामि आत्मरक्षाकरं नृणां पादौ रक्षतु गोविन्दो जङ्घे चैव त्रिविक्रमः ऊरु मे केशवः पातु कटिं चैव जनार्दनः नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः वामपार्श्वं तथा विष्णुर् दक्षिणं मधुसूदनः बाहू वै वासुदेवश्च
हृदि दामोदरस्तथा कंठं रक्षतु वाराहः कृष्णश्च मुखमण्डलं माधवः कर्णमूले तु ऋषिकेशश्च नासिके नेत्रे नारायणो रक्षे ललाटं गरुडध्वजः कपोलौ केशवो रक्षेत् द्वैकुण्ठः सर्वतो दिशं श्रीवत्साङ्कश्च सर्वेषा मङ्गानां रक्षको भवेत् पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहश्च नैऋत्यां माधवोऽवतु पुरुषोत्तमो वारुण्यां वायव्यां च जनार्दनः गदाधरस्तु कौबेर्या मीषान्यां पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनम् सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः विष्णुपञ्जरविष्टोऽहं विचरामि महीतले राजद्वारे पथे घोरे सङ्ग्रामे शत्रुसङ्कटे नदीषु च रणे चैव चोरव्याघ्रभयेषु च डाकिनीप्रेतभूतेषु भयं तस्य न जायते रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर रक्षन्तु देवताः सर्वा ब्रह्मविष्णुमहेश्वराः जले रक्षतु वाराहः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमाः पन्थानं दुर्गमं रक्षेत् सर्वमेव जनार्दनः रोगविघ्नहतश्चैव ब्रह्मा गुरुतल्पगः स्त्रीहन्ता बालघाती च सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः अपुत्रो लभते पुत्रं धनार्थी लभते धनं विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम् आपदो हरते नित्यं विष्णुस्तोत्रार्थसंपदा यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमं मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः सर्वकामं लभेदस्य पठनान्नात्र संशयः जले विष्णुस्थले विष्णुः पर्वतमस्तके ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत् ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनं त्रिपुरं दहमानस्य हरस्य ब्रह्मणो हितं तदहं संप्रवक्ष्यामि आत्मरक्षाकरं नृणां पादौ रक्षतु गोविन्दो जङ्घे चैव त्रिविक्रमः ऊरु मे केशवः पातु कटिं चैव जनार्दनः नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः वामपार्श्वं तथा विष्णुर् दक्षिणं मधुसूदनः बाहू वै वासुदेवश्च हृदि दामोदरस्तथा कंठं रक्षतु वाराहः कृष्णश्च मुखमण्डलं माधवः कर्णमूले तु ऋषिकेशश्च नासिके
नेत्रे नारायणो रक्षे ललाटं गरुड़ध्वजः कपोलौ केशवो रक्षे द्वैकुंठः सर्वतो दिशं श्रीवत्सांकश्च सर्वेशा मंगानां रक्षको भवेत् पूर्वस्यां पुंडरीकाक्ष आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहश्च नैऋत्यां माधवोवतु पुरुषोत्तमो वारुण्यां वायव्यां च जनार्दनः गदाधरस्तु कौबेर्या मीशान्यां पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनम् सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः विष्णुपञ्जरविष्टोऽहं विचरामि महीतले राजद्वारे पथे घोरे संग्रामे शत्रुसंकटे नदीषु च रणे चैव चोरव्याघ्रभयेषु च डाकिनी प्रेतभूतेषु भयं तस्य न जायते रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर रक्षन्तु देवताः सर्वा ब्रह्मविष्णुमहेश्वराः जले रक्षतु वाराहः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमाः पन्थानं दुर्गमं रक्षेत् सर्वमेव जनार्दनः रोगविघ्नहतश्चैव ब्रह्मा गुरुतल्पगः स्त्रीहन्ता बालघाती च सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः अपुत्रो लभते पुत्रं धनार्थी लभते धनं विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम् आपदो हरते नित्यं विष्णुस्तोत्रार्थसंपदा यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमं मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः सर्वकामं लभेदस्य पठनान्नात्र संशयः जले विष्णुस्थले विष्णुः पर्वतमस्तके ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत् ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणं उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनं त्रिपुरं दहमानस्य हरस्य ब्रह्मणोहितं तदहं संप्रवक्ष्यामि आत्मरक्षाकरं नृणां पादौ रक्षतु गोविन्दो जंघे चैव त्रिविक्रमः ऊरु मे केशवः पातु कटिं चैव जनार्दनः नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः वामपार्श्वं तथा विष्णुर् दक्षिणं मधुसूदनः बाहू वै वासुदेवश्च हृदि दामोदरस्तथा कंठं रक्षतु वाराहः कृष्णश्च मुखमण्डलं माधवः कर्णमूले तु ऋषिकेशश्च नासिके नेत्रे नारायणो रक्षे ललाटं गरुड़ध्वजः कपोलौ केशवो रक्षेत् द्वैकुंठः सर्वतो दिशं श्रीवत्सांकश्च सर्वेशा
मंगानां रक्षको भवेत्। पूर्वस्यां पुंडरीकाक्ष आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहश्च नैऋत्यां माधवोवतु पुरुषोत्तमो वारुण्यां वायव्यां च जनार्दनः। गदाधरस्तु कौबेर्या मीशान्यां पातु केशवः। आकाशे च गदा पातु पाताले च सुदर्शनम्। सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः। विष्णुपञ्जरविष्टोऽहं विचरामि महीतले। राजद्वारे पथे घोरे संग्रामे शत्रुसंकटे नदीषु च रणे चैव चोरव्याघ्रभयेषु च डाकिनी प्रेतभूतेषु भयं तस्य न जायते। रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर। रक्षन्तु देवताः सर्वा ब्रह्म विष्णु महेश्वराः। जले रक्षतु वाराहः स्थले रक्षतु वामनः। अटव्यां नारसिंहश्च सर्वतः पातु केशवः। दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चंद्रमाः। पन्थानं दुर्गमं रक्षेत् सर्वमेव जनार्दनः। रोगविघ्नहतश्चैव ब्रह्मा गुरुतल्पगः। स्त्रीहन्ता बालघाती च सुरापो वृषलीपतिः। मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः। अपुत्रो लभते पुत्रं धनार्थी लभते धनं। विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम्। आपदो हरते नित्यं विष्णुस्तोत्रार्थसंपदा। यस्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमम्। मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति। गोसहस्रफलं तस्य वाजपेयशतस्य च। अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः। सर्वकामं लभेदस्य पठनान्नात्र संशयः। जले विष्णुस्थले विष्णुर् विष्णुः पर्वतमस्तके। ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत्। ओम विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणं। उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनं। त्रिपुरं दहमानस्य हरस्य ब्रह्मणोहितं। तदहं संप्रवक्ष्यामि आत्मरक्षाकरं नृणां। पादौ रक्षतु गोविन्दो जंघे चैव त्रिविक्रमः। ऊरु मे केशवः पातु कटिं चैव जनार्दनः। नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः। उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः। वामपार्श्वं तथा विष्णुर् दक्षिणं मधुसूदनः। बाहु वै वासुदेवश्च हृदि दामोदरस्तथा। कंठं रक्षतु वाराहः कृष्णश्च मुखमण्डलम्। माधवः करणमूले तु ऋषिकेशश्च नासिके। नेत्रे नारायणो रक्षे ललाटं गरुडध्वजः। कपोलौ केशवो रक्षेत् द्वैकुण्ठः सर्वतो दिशं। श्रीवत्साङ्कश्च सर्वेषा मङ्गानां रक्षको भवेत्। पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहश्च नैऋत्यां माधवोवतु
पुरुषोत्तमो वारुण्याम वायव्याम च जनार्दनः गदाधरस्तु कौबेर्या मीशान्याम पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनम् सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः विष्णुपञ्जरविष्टोऽहम् विचरामि महीतले राजद्वारे पथे घोरे संग्रामे शत्रुसंकटे नदीषु च रणे चैव चोरव्याघ्रभयेषु च डाकिनी प्रेतभूतेषु भयं तस्य न जायते रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर रक्षन्तु देवताः सर्वा ब्रह्म विष्णु महेश्वराः जले रक्षतु वाराहः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चंद्रमाः पन्थानं दुर्गमं रक्षेत् सर्वमेव जनार्दनः रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पगः स्त्रीहन्ता बालघाती च सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः अपुत्रो लभते पुत्रं धनार्थी लभते धनं विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम् आपदो हरते नित्यं विष्णुस्तोत्रार्थसंपदा यस्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमं मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः सर्वकामं लभेदस्य पठनान्नात्र संशयः जले विष्णुस्थले विष्णुः पर्वतमस्तके ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत् ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनं त्रिपुरं दहमानस्य हरस्य ब्रह्मणो हितं तदहं संप्रवक्ष्यामि आत्मरक्षाकरं नृणां पादौ रक्षतु गोविन्दो जंघे चैव त्रिविक्रमः ऊरु मे केशवः पातु कटिं चैव जनार्दनः नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः वामपार्श्वं तथा विष्णुर् दक्षिणं मधुसूदनः बाहू वै वासुदेवश्च हृदि दामोदरस्तथा कंठं रक्षतु वाराहः कृष्णश्च मुखमण्डलं माधवः करणमूले तु ऋषिकेशश्च नासिके नेत्रे नारायणो रक्षे ललाटं गरुडध्वजः कपोलौ केशवो रक्षेत् द्वैकुण्ठः सर्वतो दिशं श्रीवत्साङ्कश्च सर्वेषा मङ्गानां रक्षको भवेत् पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहश्च नैऋत्यां माधवोऽवतु पुरुषोत्तमो वारुण्यां वायव्यां च जनार्दनः गदाधरस्तु कौबेर्या मीशान्यां पातु केशवः आकाशे च गदा पातु
पाताले च सुदर्शनम् सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः विष्णुपञ्जरविष्टोऽहम् विचरामि महीतले राजद्वारे पथे घोरे संग्रामे शत्रुसंकटे नदीषु च रणे चैव चोरव्याघ्रभयेषु च डाकिनी प्रेतभूतेषु भयं तस्य न जायते रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर रक्षन्तु देवताः सर्वा ब्रह्म विष्णु महेश्वराः जले रक्षतु वाराहः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चंद्रमाः पन्थानं दुर्गमं रक्षेत् सर्वमेव जनार्दनः रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पगः स्त्रीहन्ता बालघाती च सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः अपुत्रो लभते पुत्रं धनार्थी लभते धनं विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम् आपदो हरते नित्यं विष्णुस्तोत्रार्थसंपदा यस्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमं मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः सर्वकामं लभेदस्य पठनान्नात्र संशयः जले विष्णुस्थले विष्णुः पर्वतमस्तके ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत् ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनं त्रिपुरं दहमानस्य हरस्य ब्रह्मणोहितं तदहं संप्रवक्ष्यामि आत्मरक्षाकरं नृणां पादौ रक्षतु गोविन्दो जंघे चैव त्रिविक्रमः ऊरु मे केशवः पातु कटिं चैव जनार्दनः नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः वामपार्श्वं तथा विष्णुर् दक्षिणं मधुसूदनः बाहू वै वासुदेवश्च हृदि दामोदरस्तथा कंठं रक्षतु वाराहः कृष्णश्च मुखमण्डलम् माधवः करणमूले तु ऋषिकेशश्च नासिके नेत्रे नारायणो रक्षे ललाटं गरुडध्वजः कपोलौ केशवो रक्षेत् द्वैकुण्ठः सर्वतो दिशं श्रीवत्साङ्कश्च सर्वेषा मङ्गानां रक्षको भवेत् पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहश्च नैऋत्यां माधवोऽवतु पुरुषोत्तमो वारुण्यां वायव्यां च जनार्दनः गदाधरस्तु कौबेर्या मीशान्यां पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनम् सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः विष्णुपञ्जरविष्टोऽहं विचरामि महीतले
राजद्वारे पथे घोरे संग्रामे शत्रु संकटे नदीषु च रणे चैव चोर व्याघ्र भयेषु च डाकिनी प्रेत भूतेषु भयं तस्य न जायते। रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर रक्षन्तु देवताः सर्वा ब्रह्म विष्णु महेश्वराः। जले रक्षतु वाराहः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः। दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चंद्रमाः। पन्थानं दुर्गमं रक्षेत् सर्वमेव जनार्दनः। रोगविघ्नहतश्चैव ब्रह्महा गुरुतल्पगः। स्त्रीहन्ता बालघाती च सुरापो वृषलीपतिः। मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः। अपुत्रो लभते पुत्रं धनार्थी लभते धनं विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम्। आपदो हरते नित्यं विष्णुस्तोत्रार्थ संपदा। यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमं। मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति। गोसहस्रफलं तस्य वाजपेयशतस्य च। अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः। सर्वकामं लभेदस्य पठनान्नात्र संशयः। जले विष्णु स्थले विष्णुर् विष्णुः पर्वतमस्तके। ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत्। इति श्री ब्रह्मांड पुराणे इंद्रनारद संवादे श्री विष्णु पंजर स्तोत्रम् संपूर्णम्।